त्रिनेत्राय घोरसंहारः सकललोकाय सर्वभूताय सत्यसाक्षात्करः ॐ शिवोऽहं ॐ शिवोऽहं रुद्रनामं भजेऽहं हर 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 महादेव। ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः सिंहाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे